ಕಲ್ಯಾಣ ವಿಶ್ವದ ಕಲ್ಯಾಣ ವೆಂಕಟೇಶ ಕಲ್ಯಾಣ ವಿಶ್ವದ ಕಲ್ಯಾಣ. प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ
శ్రియకాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్థే శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే అస్మిన్ వర్తమానే వ్యావహారిక శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీభూమి నీలాసమేతస్య శ్రీ శ్రీనివాసస్వామినః కళ్యాణోత్సవం కర్మాంగం మమ. గృహస్థులు వారి యొక్క గోత్రాన్ని మనసులో స్మరించుకోండి. వారి పేరు, ధర్మపత్ని పేరు, కుటుంబ సభ్యుల పేర్లు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి కోరికలని, ప్రార్థనని స్వామివారికి విన్నవించుకోవాల్సింది. సహ కుటుంబానాం సహ పరివారాణాం సహ బాంధవానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ఉత్తరోత్తర కైంకర్యాణాం అభివృద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామి కరుణ కటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం కళ్యాణోత్సవం ఆచార్యముఖేన అహంకారయిష్యే. సర్వం శ్రీనివాసార్పణమస్తు. వరదరం విష్ణుం శువర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతి. యస్యద్రదవక్త్రాద్యాః పార్షద్యాః పరషదం విఘ్నం నిఘ్నంతి సతతం సక్సేనందమాశ్రయే. శ్రౌతస్మార్తాదికం కర్మ నిఖిలం మేన సూత్రం తస్మై సమస్త వేదార్థ విదే విఖనసే నమః. శృతిస్మృతిరదే పూర్ణం శాస్త్రకల్లోల సంకులం విష్ణుభక్తతకం శుద్ధం వందే శ్రీవిఘ్నోర్ణవం. ప్రాణానామ్యా ఓం భూః ఓం భువః ఓం స్వః ఓం మాః ఓం జనః ఓం తపః ఓం సత్యం ఓం తత్సవితుర్వరేణ్యం భర్గో దేవस्य धीमहि धियो यो नः प्रचोदयात्. देवमापो ज्योतिरसामृतं ब्रह्म भूर्भुवस्वरम् अस्यां शुभदौ देवस्य भवतो नारायणस्य श्रियःपदे पुरुषोत्तमस्य श्रीभुवनेडा समेतस्य श्री श्रीनिवासस्वामिनः
वैवाहिकोत्सकर्माङ्गं स्थण्डिन प्रतिपरिस्नादि सर्वोक्तन्त्रविशुद्धत्वं शान्तत्वं स पुण्यावाचकर्म करिष्यन् आदौ निर्विघ्नेन विश्वक्सेनाराधनं तदङ्गपूर्वेकरकाराधनं करिष्ये ॐ धारासप्तश्रमान् शेषु सरत्सरत्सुरपूर्देषु अपोभिर्णन् प्रतिपादेशे घृणां नत्तां त्रिगं धर्म इदमापस्वा शोधमा शान्ता शान्तमा शुभा शोधमा पोदा पोदमा पुण्याः पुण्यतमा मेध्या मेध्यतमा मृतां तरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्रश्मिः आपो वायुगं सर्वं विश्वा भूतान्यापः प्राणावापः पशुवापो नमापः सम्राडापो विराडापः स्वराडापः छन्दाविश्वापो ज्योतिषापो योगिषापो सत्यमापः सर्वा देवतापो भूर्भस्वरापोम् अस्मिन् कुम्भे अङ्गासेत्रावाहयामि एते शतम्बरणे सहस्रमज्ञाः पाठाविदाः पुत्र तेभ्योऽन्द्रस्तोतविष्णुरिष्वे देवामुञ्चन्दमदस्वस्य वरुणमावाहयामि बृहस्मावाहयामि रक्ताम्बरमावाहयामि यादस्मृतिमावाहयामि वरुणाय नमः वरुणस्येदमासनं वरुणाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमार्घ्यं समर्पयामि यतः प्रतस्त्रोत्र्याभरणोपवेतपुष्पगन्धदोपदीपालङ्कारार्थाः विवेक्षता सर्वोपचाराः सर्वतीर्थेरं पुण्यं भावनं सर्वकारणं विष्णुपादोद्धवं शुद्धं सर्वमङ्गलदायिन करिष्यमाणसकलं निर्विघ्नेन प्रसमाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनन्दर्बाहुं शङ्खचक्रसंयुतं व्याप्तिं सङ्केतं शुभर्थवाहनं पूर्वाषाढोद्धवं देवं दक्षिणां कुमच्चेत् आग्नेयस्माद्दामेत्ताक्षेदात्तमेतोत्सम्भव वैराजन्ते सतनिहत्तां प्रेक्ष्यां दिशोभिधानामनादिः यामे शस्तान् दन्तान् दातु ॐ भूः पद्माकारण्डैश्चक्षेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि तत्तत्नीं सूत्रतीमावाहयामि वामे ज्यामावाहयामि तत्तत्नीसेदमासनं विश्वक्सेनाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचुं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि विश्वक्सेनस्पदा राजा भगवान् सर्वकर्मणा तस्मान्ज्ञानमुपास्यता कर्मणान् विज्ञान्ति आरम्भे कर्मणान् पुष्टे विज्ञानान् समाप्य कुर्यात् सविर्भारस्य विश्वक्सेनस्य पूजनं भगवद्भिर्निघ्नातः पुण्यः पुण्याहं वाचयिष्ये ॐ वाच्यतां सुपुण्याहं करोमि कुरुष्वास्तप्रोक्षणमस्तु प्रजापतिप्रियतां प्रेतां भगवान् प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्त्वा हितयः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्त्वा हितयः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्त्वा हितयः शुभानि वर्धन्तां वर्धन्तां शुभानि ॐ मतो देवाः मन्त्रतो विष्णुचक्रमे पृथिव्या सप्तधामिः इदं विष्णुचक्रमे त्रयधानदेवदं समूढमस्वागं सरे त्रीणिपदाव चक्रमे विष्णुगोपादाभ्यः ततो धर्माणि धारयन्ये विष्णोः कर्माणि विस्तेतोः वृतानि वस्ति इन्द्रस्य जसखः तद्विष्णोः परमं पदं सदा संसूर्यः दिवीवचक्षुराततं तद्विप्रासो पुण्यवोजार्ध्रभागं तत्सविन्दते विष्णोर्जत्परमं पदं द्रविणोदाद्रुणसस्तरस्य द्रविणोदासरस्य सते द्रविणोदा वीरोदिषण्णो द्रविणोधाराः अस्ति दीर्घमायुः यत्पुण्यं नक्षत्रं तद्वत्कुर्विदोपविशं यदा वै सूर्यवदेति यत् नक्षत्रं नैति यावत् सूर्यगच्छेति यत्र अन्यं पश्येति तावत्कृतेत्कारी स्यात् पुण्याः यवकुरुते ॐ भूहतिव्रकृष्टायां स्यां श्रीनिवासस्वामिनो वैवाहिकोत्सकर्माङ्गं तण्डिलपरिवेशनासुरोत्तन्त्रविशुद्धत्वं शान्तत्वं स पुण्यावाचमणि पुण्यां भ्रन्तः भ्रन्तु पुण्यां कर्मणोऽस्तु कर्मण पुण्यां भ्रन्तः भ्रन्तु पुण्यां कर्मणोऽस्तु कर्मण पुण्यां भ्रन्तः पुण्यां कर्मणोऽस्तु स्थिनेन्द्रोऽर्धस्वास्न पूषा शुभेदाः स्वस्ति नस्तार्क्षरिष्णीमि स्वस्ति न बृहस्पतिर्ददातु ददातु ओं भूभुवतिपुरकृष्टायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं तण्डिलपरिवेशनासुरोत्तन्त्रविशुद्धत्वं शान्तत्वं संज्ञावाचर्मणि वृद्धिं स्वस्तिं भ्रन्तः भ्रन्तो कर्मणे स्वस्ति कर्मणस्तिं भ्रन्तः भ्रन्त कर्मणे स्वस्ति कर्मण स्वस्तिं भ्रन्तः भ्रन्त कर्मणे स्वस्ति वृद्ध्यास्माव्यनं सां सद्यां तनुदेवं तथैर्नोऽस्तु अनुराधान् हविषावर्ध्यन्तः सिद्धञ्जीवें सदस्वीराः ओं भूभुवतिपुरकृष्टायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं तण्डिलपरिवेशनासुरोत्तन्त्रविशुद्धत्वं शान्तत्वं सपुण्यावाचर्मणि वृद्धिं भ्रन्तः भ्रन्तो कर्मरुद्धतां कर्मवृद्धिं भ्रन्तः भ्रन्त कर्मरुद्धतां कर्मवृद्धिं भ्रन्तः भ्रन्तु कर्मरुद्धतां वृद्धिः समृद्धिः पुण्या समृद्धिः आपोहिष्टामय भोस्तान ऊर्जितातनां हेरणाय चक्षुषे योपस्वदमार्दस्तस्य भार्ये तेनावुष्टीर्यमात्रः तस्मारङ्गमावो चक्ष्याय जन्मधा आपो जनेताजनः हिरण्यवर्णास्य पावकायः जातः कस्य भोजाः सुन्दरः अग्नियागर्भं द्रविरूपास्तानः पश्यकृत्स्वाना भवन्तु पवमानस्वर्जिनः पवित्रेण विदर्शिणी यपोता समनात्मा पुनन्तमादेवजनाः पुनन्तमनवधिया पुनन्त विश्वायमः जातवेदः पवित्रवदे पवित्रेण ब्राह्मा शुक्रेण देवदिद्यते अग्ने कृत्वा कृतमृणु यत्ते येन देवाः पवित्रेण आत्मानं पुनदेस्ताः तेन सहस्रधारेण पावमान्यः पुनन्तमां
प्राजापत्यं पवित्रं शतोद्यां गम्भीरण्यं तेन ब्रह्मविदा वयं भूतं ब्रह्म पुनीमहे इन्द्रस्नेति सामाप्ना राजाः प्रणुनाभिप्नात्मा जातवेदा मोर्जयन्त्वाप्नातु तच्छयोरावृणीमहे गातं यज्ञाय गातं यज्ञवते दैवीः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातभेषजं षण्णास्तद्विदेः षण्चतुष्पदे ॐ शान्तिः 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 प्राच्यान्ति देवार्तुजा मार्जयन्तां दक्षिणाजान्तिस्मासाः पितरा मार्जयन्तां प्रतीच्यान्तिशिग्रहाः पशुवा मार्जयन्तां उदेहेच्यान्तिश्चा भोषदेव वनस्पतयः मार्जयन्तां ऊर्ध्वायाः मितेज्ञसंवत्सरो यज्ञवतिर्मार्जयन्ताम् अधोधराधरे नागेभ्यो मार्जयन्ताम् वास्तोःस्पदे प्रजानि यस्मान् सा वेश्वानमेव भवानः इत्येमहे प्रजन्नो शश्वत्सन्ने दत्वदे सञ्चतुष्पदे वास्तोःस्पदे शक्मया संसदा ते सक्षिमहि तैरण्या गातमत्याः आवक्षेमतयो गेरुन्नो यूयं पादस्तस्तभिस्तदानः अमीवः वास्तोःस्पदे विश्वारूपाण्याभ्यन्ने सखा सेवयेधनः अणोरणीयान् महतो महीयान् आत्मा गुहायानि दोष्यन्तोः तमःकृतं वस्यति पीतशोको धातुः प्रसादाहान् मेमानमीशं सप्तः प्राणाः प्रभवन् सप्ताः सप्तार्च समिधः सप्तजिह्वाः सप्तैमे लोकायेश्वरन्त्य प्राणा गुहास्यां नीताः सप्त सप्त अतः समुद्रागिरयः सर्वे सान्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधयो रसाः स्तुतेनेषु भूततिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवी कवीनां ऋषर्विप्राणां मेषो मृगाणां शेनो गृध्रानागसैतर्पणानागस्वमः पवित्रमत्येधिरेपन्ने अजामेकां लोहितशुक्लकृष्णां बह्वी प्रजां जयन्तीं स्वरूपाम् अजोष्येकोच्यमानो निषेधे जहात्येनां भक्तभोगामजोऽन्यः वर्णान्माय सक्सेनान् पुनः पाद्याचं सर्पयामि वर्णान्माय सक्सेनाय तापासा गुडाभारनिवेदयां ताम्बूलं सर्पयामि सुवर्णपुष्पक्षणां समर्पयामि शोभनार्थं क्षेमाय पुनरागमनाय च
स्वामिनः वैवाहिकोत्सकर्म अङ्गं प्रतिसरदेवतापूजाञ्च करिष्ये ॐ शुचिवो हव्यां षण्णोन्धत्तान्ध्रसोर्जत्तां स्वयंभरग्रीं तें ताय नागराजमावाहयामि सात्शेषमावाहयामि शेषमावाहयामि अनन्तमावाहयामि प्रसरदेवताभ्यो नमः इदमासनम् इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाच्यं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि हरिः ॐ स्वस्ति नोः मीतामश्वना भगः स्वस्ति देववेदनरुणः स्वस्ति पूषां सरोदातनः स्वस्ति द्यावाः पृथिवी सुचेतनाः स्वस्ति वायुं पभ्रामहे सोमं स्वस्ति भुवनस्य स्पतिः बृहस्पतिं सर्वगणं स्वस्ति स्वस्ति आदित्यासो वन्दनः विश्वे देवानो अद्या स्वस्ति वैश्वानरोऽवतरज्ञ स्वस्ति देवावन्त्रिवः स्वस्ति स्वस्ति नः रुद्रः पात्तमसः स्वस्ति मित्रावरणा स्वस्ति वत्थेरेवती स्वस्ति नीन्द्रश्च अग्निश्च स्वस्ति नः इति कृधि स्वस्ति पन्थामणिचरेम सूर्या चन्द्रमसा आमिव पुनःताघ्नता जानता सङ्गमेमहि स्वस्तेनन्तार्क्षमरिष्टिनीं महद्भूतं वायसं देवतानाम् असरघ्नमिन्द्रासगं समत्सु बृहद्दशानां वारयेम अम्हों च माङ्गिरः सञ्जयं च स्वस्त्यात्रेयं मनसा शताक्षं प्रेतपाणिशरणं प्रपद्ये संबाधे सभयन्नोऽस्तु शुभगं शुभम्
स्वामिनः वैवाहिकोत्सकर्म अङ्गम् आघार होमकर्म ऋषि ओम यतोन्विन्द्रं स्वाहां शुद्धं शुद्धेन साम्नाः शुद्धैरुक्तैर्वाह रुद्धांशं शुद्धाशीर्वाहानुमुक्तु मयि देवाद्रणमाजन्ता मयि होतारावण्यन्तु पूर्वेरिष्टास्यां तन्वातीराः मह्ये जन्तव्यान् हव्यागोतु सत्यां सौम्यस्तु हे नामानिगाहं कथमच्चनाहं विश्वे देवाः अभिवोचता मे पुद्धन्यमानमस्यां मेध्यां बाप्मानमजमानस्यन्तु शिवानुसन्तु प्रदेशस्तु जातवेद भुवनश्रेयसे हिंसदपदर्जनशदेः अग्निमश्वत्थादव्यवागं शमीगर्भार्जनं व्याम्याभूः गतःपदैको गतयानुरग्ने गते समिद्धो गतमस्यान्नम् आयुप्रयागमनेस्वा सरस्तेन मन्यस्वा देवसवितप्रसवा ब्रह्मज्ञानं ब्रह्मसाध्वीमस्रचावेनावः तबुद्ध्यामास्विष्टासश्चानुमतशिवः ब्रह्माणमावाहयामि प्रजातिमावाहयामि पितामहमावाहयामि हिरण्यमावाहयामि ब्रह्मणेन्मायदमासनं सोमोदेन सोमारवन्तमासोमवेदं कर्मणि दातु साधन्यं त्रिगं तवें पितृश्रवणमदातस्मै सोमावाहयामि यज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमस्येदमासनं ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावत्यन्तर्नागस्यपटेजमानोऽस्तु अप्तर्षीणागं सुतामित्रलोकस्तत्रिमं यज्ञमिजमांशदेहि ओं प्रोक्ष सोमं प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावत्यन्तर्नागस्यपटेजमानोऽस्तु अप्तर्षीणागं सुतामित्रलोकस्तत्रिमं यज्ञं यजमांशदेहि ओं प्रोक्ष पवित्रेः स्व वैष्णव्ये स्व अग्निये स्व वायुभूते स्व विष्णुर्मनसा भूते स्व यज्ञस्य पावने स्तः परसरस पवित्रेः स्व वैष्णव्यो देवसवितपसोपना त्वच्छिद्रेण पवित्रेण वसोत् सूर्यस्थिरस्व आपो देवीरग्रे भुवोग्रे भुवोग्रिं यज्ञं नेताग्रे यज्ञमतिं दत्त युष्माणीन्द्रवन्तूर्ययुजं दृणुरे प्रोक्षितास्ता विष्णवे नमः दक्षिणता विष्णुस्तुपसि पश्चिमस्तो दत्तान् देवेभ्यो विष्णुस्तुपसि धृतासि धृतासि ध्रुवासि तारणासि वानस्पत्यो देवेभ्यः सन्दस्व ब्रह्मण्णवः प्रणेष्यामि यजमानवादमिच्छा प्रणयज्ञं देवतावद्यतन्नागस्यविषयजमानोऽस्तु सप्तर्षीणागं सुतां मित्रलोकस्तत्रिमं यज्ञं यजमांशदेहि ओं प्रणय सोमापः प्रणेष्यामि यजमानवादमिच्छा प्रणयज्ञं देवतावद्यतन्नागस्यविषयजमानोऽस्तु सप्तर्षीणागं सुतां मित्रलोकस्तत्रिमं यज्ञं यजमांशदेहि ओं प्रणय को वः प्रणयतु स वः प्रणयत्वापो देवी प्रणयानि यज्ञं संसादयन्तनः इदं वदन्ति गतपृष्ठावदासहस्रमुषं यजमान्यञ्चदेहि दक्षप्रद ब्राह्मण तीर्थेन प्रियात्मावाहयामि इन्द्रमावाहयमग्निमावाहयं सोममावाहयमग्निमावाहयं सोममावाहयामि अग्निशोमावाहयं प्रियात्मावाहयं ब्रह्माणमावाहयं इन्द्रमावाहयं वसुनावाहयं मर्तमावाहयं रुद्राणावाहयामि अपोपस्पृश्य ओं श्री महाविष्णुमावाहयं बृहस्पतिमावाहयं मित्रमावाहयं वरुणमावाहयं ऐत्यानावाहयं अश्विनामावाहयं पुषणमावाहयामि कक्षमावाहयामि कक्ष सोमावाहयामि उपासनयज्ञमावाहयामि यज्ञदिश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापतिष्ठनपां इन्द्राष्टनपाग्नेष्टनपां सोमाष्टनपाग्नेष्टनपामि सोमाष्टनपाग्नि सोमाहाभ्याण्डष्टनपां प्रजापतिष्ठनपां ब्रह्मणेष्टनपां इन्द्राष्टनपामि वसुभ्योष्टनपां मरुद्भ्योष्टनपां रुद्रेभ्योष्टनपामि अपोपस्पृश्य ओं श्री महाविष्णुवेष्टनपामि मित्राष्टनपां वृणाष्टनपां आदित्येभ्योष्टनपां शुभ्याष्टनपां पुष्णेष्टनपां कक्षाष्टनपामि कक्षदेवसोमाष्टनपामि उपासनयज्ञाष्टनपामि यज्ञदिश्वेभ्यो देवेभ्योष्टनपामि सर्वदेवेभ्योष्टनपामि आज्यन्त्रप्रतिश्रियामि चरन्त्रप्रतिश्रियामि अग्ने ज्योतिषि समितद स्वाहा अमृतं स्वारुणमसि अन्तर्दंशोऽन्तर्धारादयः प्रतिष्ठारक्षप्रतिष्ठारादयः चिक्वस्वाम्ना त्वच्छिद्रेण पवित्रेण सूर्यसरस्वे स्वाहा वाक्पतिस्वाम्ना त्वच्छिद्रेण पवित्रेण सूर्यसरस्वे स्वाहा देवस्वास्वताम्ना त्वच्छिद्रेण पवित्रेण स्पर्शयित्वा अध्यर्च अक्षतादिर्भिरिमामि अग्निष्टगाध्यनस्तेकाच शतञ्च सहस्रञ्च यद्भिरन्ति समुद्राक्षिमन्यन्तान्तः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः ब्रह्मणे नमः सोमाय नमः अग्ने नमः जातवेदसे नमः सहोसे नमः वृप्रसे नमः पंक्तिरासे नमः सर्पिणे नमः वैश्वानराय नमः अग्निपुरुषाय नमः ऐतेन्मन्यस्वा नृतेन्मन्यस्वा सरस्तेन्मन्यस्वा देवदप्सवा षष्टिशतसहस्राः नितमक्षमर्भधमानया ऐन्त्यत्मात्मा जातवेदस्येनेतुस्तवदेजयद्वदेजास्मान् प्रजापशुब्रह्मोत्सेनान्नाद्येन समेध्य अस्मिनोपाखण्डे ब्रह्मन् संस्थम् आधास्याधस्व समेधे स्वाहा वायुव्यादाग्ने अन्तं प्रजापते स्वाहा नित्यादिशानान्तम् इन्द्राय स्वाहा अग्ने स्वाहा सोमाय स्वाहा अग्निशोमाभ्यः स्वाहा प्रजापते स्वाहा ब्रह्मणे स्वाहा इन्द्राय स्वाहा वसुभ्यः स्वाहा मरुद्भ्यः स्वाहा रुद्रेभ्यः स्वाहा अवोपस्पृश्य
ओम श्री महाविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा शुभ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेव सोमाय स्वाहा औपासनेज्ञाय स्वाहा यज्ञदिश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिगाजातिं सावित्र्याग्रेत्वा व्याजज्योति ओम भू स्वाहा ओम भो स्वाहा ओम स्व स्वाहा ओम भूर्भो स्व स्वाहा ऐते नमकस्थाः नमते नमकस्थाः सरस्ते नमकस्थाः देवसवितः प्रासामीः ओम भूतिविरोत्यष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गम् आघार होमान्ते सर्वमन्त्रिपर्यातृणात् प्रायस्तात् मतो देवादिवैष्णवं मोक्षे ऐतेन मनिस्वा नमतेन मनिस्वा सरस्तेन मनिस्वा देवतपस्वा ओम मतो देवाहंत्रदविष्णुचक्रमे पृथिव्या सप्तधां विस्वाहा इदं विष्णुचक्रमे त्रयधान देवनं समूढमस्वागं श्रे स्वाहा त्रीणि पदाब्जक्रमे विष्णुगोपादाभ्यादधर्मान् धारयन् स्वाहा विष्णोः कर्माणि पश्येतोः वृतानुसेन्द्रसेज्जसखा स्वाहा तद्विष्णोः परमं पदं सदा प्रसंसूर्यः दिवि वचक्षरादग् स्वाहा तद्व्यप्रास वन्यमोजार्ध्रवागं दत्सविन्दते विष्णोरित्परं पदग् स्वाहा ओम भू स्वाहा ओम भो स्वाहा ओम स्व स्वाहा ओम भूर्भुवः स्वः स्वाहा ऐते नमकस्थाः नमते नमकस्थाः सरस्ते नमकस्थाः देवसवितः प्रासामीः नारायण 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 नी नाममे गतिक नारायण నీ నామమే గతిక కోరికలు మాకు కొనసాగుటకు నారాయణ నీ నామమే గతిక కోరికలు మాకు కొనసాగుటకు నారాయణ నీ నామమే గతిక కోరికలు మాకు కొనసాగుటకు నారాయణ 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 పై ముందట భవజలధి పై పై ముందట భవజలధి దాపు వెనుక చింతాజలధి పై పై ముందట భవజలధి దాపు వెనుక చింతాజలధి చాపలము నడుమ సంసార జలధి చాపలము నడుమ సంసార జలధి తేపయేది ఇవి తెగనీదుటకు చాపలము నడుమ సంసార జలధి తస్యాగ్నే భార్యవమాః మోదః ప్రమోద ఆనందః ముష్కయోర్నిధస్వః తృతైవ కామ్య సదృప్యాని దక్షిణానాం ప్రతిగృహే घृणाहि घृतवती सवितराधिपत्यै पयस्तु तेनन्तराशानोऽस्तु ध्रुवादिशां विष्णुपत्निघोरास्येषानासादो यामनोदाः बृहस्पतिर्मातरिस्रोतवायुस्सन्धवानावाताधिनो गृह्णन्तु इष्टम्बो दिवो वरुणः पृथिव्यास्येषानां जगतो विष्णुपत्नी श्रोतस्मात्तादिङ्गर्मणिहनं येन सूत्रितं तस्मै समस्त वेदार्थ विजय विघ्नसे नमः श्रुतिस्मृति पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्तिदकं शुद्धं वन्दे श्रीविघ्नोर्नवम् अथ भगवतो महापुरुषस्य
श्रीमदादिनारायणस्य अचिन्त्या परमशक्त्या भ्रेमाणस्य महाजलौघस्य मध्ये परिभ्रमणानाम् अनेककोटिब्रह्माण्डानां जगतमे पृथिव्यप्तेजवायुवाकाशाहङ्कारमहदव्यक्ताख्य सप्तावरणेरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्तिदिग्गजोपरि प्रतिष्ठितानाम् अतल वितल सतल नितल प्रतल महातल सतल तलातल सप्तपातालाख्य सप्तलोकानां ऊर्ध्वभागे भूलोक भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षण्लोकानां अधोभागे महानारायमाणस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामन कुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्य अष्टदिग्दण्डसुण्डादण्डोत्तम्बिते अमरावती तेजोवती संयमनी रक्षोवती सिन्धुमती गन्धवत्यलकावती यशोवती इत्यष्टदेवपुरी विराजिते इन्द्राग्ने यमनिरुत्यवर्णवायुकुबेरीशानाख्य अष्टलोकपालकपरिपालिते लोकालोकचलवलयिते लवणेक्षुसुरासर्पितधिक्षीरशुद्धोदकाख्य सप्तार्णवपरिवृते जम्बूप्लक्षकुचक्रवञ्च सागसान्मलिपुष्कराकाख्य सप्तद्वीपद्वीपते माहेन्द्रमणे सह्यदृक्तमदृक्तमद्बिन्द्यपर्यात्राख्य सप्तकुलपर्वतविराजिते भारतकिम्पुरुषहारेरावतभद्राश्वकेतुकमालकरमणकुकुर्वर्षाख्य नववर्षाणां मध्ये भरतवर्षे महासरोवराकार 50 विस्तीर्ण भूमण्डले लक्षयोजन विस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवन्ति कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे श्री आदिवराह क्षेत्रे मम अनेकजन्मसु ह्य जन्मनि च एतक्षणपर्यन्तं बाल्ययौवनकौमारवार्धिकेषु रहसि प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्तदुरितक्षयार्थं दशपूर्वेषां दशापरेषां मत्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहितदामासङ्घातपकालसूत्रादि विदेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तलैः सूर्यमण्डलपर्यन्तं गतराशीर्वर्षसहस्रावसाने एकैकतिलावकर्षणक्रमेण सर्वराश्वकरसंहितकाले श्रीहरिलोके निवासित्यर्थं त्रिणीकृत अग्निष्टोमत्राप्ताप्तोज्यां शान्तमनुवाजपेयपौण्डरीकाश्वमेधारि शतकृतपुण्यफलावात्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्य चतुर्विधमोक्षफलसिद्ध्यर्थं परव्योः अन्तर्याम्यच्चावतारस्वरूपरुणमैः भृग्वादिभिर्मन्मादिभिर्विशिष्टादिवृत्तगृह कन्यादानकल्पोक्त कन्यादानमहादानं करिष्ये। अस्य श्रीमदादि नारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रगदापद्माङ्कित कोटिसूर्यप्रकाशकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखानस आगमोक्तप्रकारेण आङ्गीर्ष बाहस्पत्य भारद्वाज त्रयार्षे प्ररान्वित भारद्वाज गोत्रोद्भवस्य परव्यूह अन्तर्यामि अर्चावतारूपस्य श्रीमहाविष्णोः परब्रह्मणोर्नप्त्रे आङ्गीर्ष बाहस्पत्य भारद्वाज त्रयार्षे प्ररान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशात् उत्पत्तिस्थितिरे कारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राय आङ्गीर्ष बारहस्पत्य भारद्वाज त्रयार्षे प्ररान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवतागण निकुट मकुट मणिगण विजृम्भित पादारविन्दस्य श्रीमहाविष्णोः आदिनारायणशर्मणः पुत्राय आङ्गीर्ष बारहस्पत्य भारद्वाज त्रयार्षे प्ररान्वित भारद्वाज गोत्रोद्भवाय भक्तलोकपरिपालनाय किरीटहार केयूर दिव्याभरणभूषिताय कौस्तुभालङ्कृताय दिव्यपीताम्बरधराय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्य दिव्याद्भुत नित्ययौवन स्वाभावलावण्य तेजो रत्नाकराय अखिल शाखाध्यायिनो श्रवण नक्षत्रे मकर रासु जाताय श्री श्रीनिवास स्वामी परब्रह्मणे वराय ऋग्यजुस्साम धर्वण सकल वेदाध्यायिनीं भार्गवच्चवनाप्नुवान आरुवैदिल पंचार्षे प्ररान्वित भार्गवसगोत्रोद्भवीं सर्वालंकारवतीं सुरांगना संसेवित
పాదారవిందాం శ్రీమహావిష్ణోః వక్షస్థలనివాసినీం అనంతగుణాత్మికాం భృగో సంకల్పతనయాం భార్గవీం ఉత్తరఫల్గుని నక్షత్రే కన్యారాశో జాతాయాం శ్రీదేవి నామ్నీం ఇమాం కన్యాం వృణీద్వమే దాస్యామి. ఋగ్యజుస్సామధర్వణ సకల వేదాధ్యాయినీం కాశ్యప ఆవత్సారణైధ్రువ త్రయార్షే ప్రరాన్విత కాశ్యప సగోత్రోద్భవీం సర్వాలంకారవతీం సురాంగనా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం కశ్యప ప్రజాపతేః సంకల్పతనయాం కాశ్యపీం రేవతీ నక్షత్రే మీనరాశో జాతాయాం శ్రీ భూదేవి నామ్నీం ఇమాం కన్యాం వృణీద్వమే దాస్యామి. కన్యాం కనక సంపన్నాం కనకాభరణేరుదాం దాస్యాం విష్ణవే తుభ్యం బ్రహ్మలోకం జిగీర్ష్యా సాలంకృతాం మాం సాధ్వీం సుశీలాయ సుమేధసే ప్రేతోహం ప్రేక్షామి సర్వకామ్యార్థసిద్ధయే విశ్వంభరా విశ్వరూపా సాద్గుణ్య సర్వదేవతాః ఇమాం కన్యాం ప్రదాస్యామి ప్రీణాత్ కమలాపతిః. కన్యాదానసముహూర్తోऽస్తి భవంతో మహాంతో న గృహ్ణन्तు సుముహూర్తోస్తు. कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय
ಶ್ರೀನಿವಾಸಾಯ ತೇ ನಮಃ. ಸರ್ವಜ್ಞ ಅಖಿಲಾಂಡ ಕೋಟಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕ ದೇವದೇವೋತ್ತಮ ದೇವತಾ ಸಾರ್ವಭೌಮ ಕಲಿಯುಗ ಪ್ರತ್ಯಕ್ಷ ದೈವ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ದೇವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ, ಮಂಗಳಕರವಾದಂತಹ ಮಾಂಗಲ್ಯ ಪೂಜೆ ಅನ್ನುವಂತಹ ಘಟ್ಟವನ್ನು ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ, ಶುದ್ಧೋದಕದಿಂದ ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯಗಳನ್ನು ಅಭಿಷೇಕಿಸಿ ಸ್ವಾಮಿಯ ಮುಂಭಾಗದಲ್ಲಿ ಹರಿವಾಣದ ಮೇಲೆ ತೆಂಗಿನಕಾಯಿಯನ್ನು ಇರಿಸಿ ಆ ತೆಂಗಿನಕಾಯಿಯ ಮೇಲೆ ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯಗಳನ್ನು ಇಟ್ಟು ಅರಶಿಣ, ಕುಂಕುಮ, ಗಂಧ, ಪುಷ್ಪ, ಅಕ್ಷತೆ ಇವುಗಳನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಪುಷ್ಪ ಮಾಲೆಯನ್ನು, ಪತ್ರ ಪುಷ್ಪ ಫಲತೋಯಾದಿಗಳನ್ನು ಅರ್ಪಿಸಿ ಅನೇಕ ಉಪಚಾರ ಪೂಜೆಗಳನ್ನು ಕೂಡ ಸಲ್ಲಿಸಿ ಕಲ್ಯಾಣೋತ್ಸವದಲ್ಲಿ ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯ ಪೂಜೆ ಎನ್ನುವುದನ್ನು ವೈಖಾನಸಾಗಮುಕ್ತ ಪ್ರಕಾರವಾಗಿ ನೆರವೇರಿಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ದೇಶದ ನಾನಾ ಮೂಲೆಗಳಿಂದ ಬಂದಂತಹ ಭಕ್ತರು ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ತಾ ಇದ್ದಾರೆ. ಸಾಕ್ಷಾತ್ತಾಗಿ ಕೆಲವರು ಪಾಲ್ಗೊಂಡರೆ ಮತ್ತೆ ಕೆಲವರು ತಮ್ಮ ತಮ್ಮ ಮನೆಯಲ್ಲಿ ಕುಳಿತುಕೊಂಡೇ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳತಕ್ಕಂಥವರಾಗ್ತಾ ಇದ್ದಾರೆ. ಎಲ್ಲರೂ ಕೂಡ ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿ ಸ್ವಾಮಿಯ ದಿವ್ಯವಾಗಿರ್ತಕ್ಕಂತಹ ಪಾದಪದ್ಮಗಳನ್ನು ನಮಿಸುತ್ತಾ ನಾಮವನ್ನು ಸ್ಮರಿಸುತ್ತಾ ಈ ಉತ್ಸವದಲ್ಲಿ ಭಾಗಿಗಳಾಗ್ತಾ ಇದ್ದಾರೆ. ಅತ್ಯಂತ ಶ್ರದ್ಧೆಯಿಂದ ಅರ್ಚಕವರೇಣ್ಯರು ಮಂಗಳಕರವಾದಂತಹ ಕಲ್ಯಾಣೋತ್ಸವದಲ್ಲಿ ಸ್ವಸ್ತಿ ಪುಣ್ಯಾಹವಾಚನಾದಿ ಕಾರ್ಯಕ್ರಮಗಳನ್ನು ಮಾಡಿ ಈಗ ಮಾಂಗಲ್ಯ ಧಾರಣೆ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ನೆರವೇರಿಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ. ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ಶ್ರೀದೇವಿ ಭೂದೇವಿ ಅಮ್ಮನವರ ಕೊರಳಿಗೆ ಮಾಂಗಲ್ಯಗಳನ್ನು ಸಮರ್ಪಣೆ ಮಾಡ್ತಾರೆ. ವೀಕ್ಷಿಸಿ ಕೃತಕೃತ್ಯರಾಗೋಣ. ಪ್ರಜಾಪತಿಸ್ತಾಮುಖಂ ರಾಜಾ ನಮಸೃಜತ ತಂತ್ರಯೋ ವೇದ ಅನ್ವಸೃಜ್ಯಂತ ತಾನ್ ಹಸ್ತೆ ಗುರುತ ಅಧಾ ಸೀತಾ ಸಾವಿತ್ರೀ ಸುಮಂಗಳೀರ್ಯಂ ಮಧೋರಿಮಾಗಂ ಸಮೇತ ಪಶ್ಯತ ಸೌಭಾಗ್ಯಮತ್ವೈರತ್ವಾಯಾಧಾಸ್ತಂ ವಿಪರೇತನ ಶ್ರಿಯೇ ಜಾತ ಶ್ರಿಯ ನಿರ್ಯಾಯ ಶ್ರೀ ಅಂಬಯೋ ಚಲದ್ರಭ್ಯೋ ದಾದಿ ಶ್ರೀ ಅಂಬಸಾನಾಮೃತತ್ತಮಾಯನ್ ಭವಂತಿ ಸತ್ಯಾ ಸಮಿಧಾಂ ದದ್ರೌಃ ಮಾಂಗಲ್ಯಂತಂತನಾನೇನ ಲೋಕರಕ್ಷಣ ಹೇತವೇ ಕಂಠೆ ಬದ್ಧಾಂ ಸುಭಗೆ ರಕ್ಷತ್ವಂ ಭವನತ್ರಿಯಂ ಶ್ರೀದೇವ್ಯೈ ನಮಃ. ಮಾಂಗಲ್ಯಧಾರಣ ಸಮೂರ್ತೋಸ್ತಿ ಭವಂತೋ ಮಹಾಂತೋ ನ ಗೃಹ್ಣಂತು ಸುಮುಹೂರ್ತೋಸ್ತು ಸುಪ್ರತಿಷ್ಠಿತಮಸ್ತು. ಪ್ರಜಾಪತಿಸ್ತಾಮುಖಂ ರಾಜಾ ನಮಸೃಜತ ತಂತ್ರಯೋ ವೇದ ಅನ್ವಸೃಜ್ಯಂತ ತಾನ್ ಹಸ್ತೆ ಕುರುತ ಅಥಾ ಸೀತಾ ಸಾವಿತ್ರೀ ಸುಮಂಗಳೀರ್ಯಂ ಮಧೋರಿಮಾಗಂ ಸಮೇತ ಪಶ್ಯತ ಸೌಭಾಗ್ಯಮತ್ವೈ ದತ್ವಾಯಾಧಾಸ್ತಂ ವಿಪರೇತನ ಮೇಧಿನಿ ದೇವಿ ವಸುಂಧರಾ ಸ್ಯಾತ್ ಸುಧಾ ದೇವಿ ವಾಸವೀ ಬ್ರಹ್ಮವಕ್ಷಸಃ ಪಿತॄಣಾಂ ಧರೋತ್ರಂಜಕ್ಷರ್ಮಣಃ ಭೂದೇವ್ಯೈ ನಮಃ. ಮಾಂಗಲ್ಯಧಾರಣಮೂರ್ತೋಸ್ತಿ ಭವಂತೋ ಮಹಾಂತೋ ನ ಗೃಹ್ಣಂತು ಸುಮುಹೂರ್ತೋಸ್ತು ಸುಪ್ರತಿಷ್ಠಿತಮಸ್ತು.
अग्निरेत प्रथमो देवतानागं सोहस्य प्रजां सुतंति भाषात् तदेकं राजावरुणमणिधामदेग स्त्रीपुत्रमहन्नरोधात् स्वाहा इमाम् अग्निस्त्राताङ्गारभत्य प्रजां सुतंति भाषात् तदेकं राजावरुणमणिधामदेग स्त्रीपुत्रमहन्नरोधात् स्वाहा इमं मे वर्णस्य देहमद्वाचमुडिया त्वां वस्त्राचके स्वाहा तत्त्वायां ब्रह्मणा वन्दमानसाशाः तेजमानो हविर्भिः अहेडमानवर्णे हवोद्रीं समानाय प्रमोषि स्वाहा तन्नोऽग्निवर्णस्य विद्वान् देवसेडवयासिष्ठाः यजुष्ठा पंडितमस्वजाना विश्वाद्वेषां प्रमुत्य स्वाहा तत्तन्नोऽग्नेयमो भवति नेदुस्याव्यष्टौ अवयक्षुणवर्णमृदानो विहिमृडीकं सुहोनेधि स्वाहा तमग्ने अयास्यासन्मनसायतः अयासन् हव्यमूषे यानो देहि वेजग् स्वाहा ओं भू स्वाहा ओं भो स्वाहा ओं स्व स्वाहा ओं भूर्भो स्व स्वाहा ऐते नमगस्थाः नमते नमगस्थाः सरस्ते नमगस्थाः देवसवितः प्रासावीः ओं भूवति पुरोक्तष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं लाजहोमं होष्ये ऐतेर्मनिस्वा नमतेर्मनिस्वा सरस्तेर्मनिस्वा दिव्यतपसवा इमां लाजान्त आज्यमविगार्याम् इमां लाजानावपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां तदग्निरणमन्यताम् यन्नारिवब्रूतेऽग्नौ लाजानावन्ति दीर्घायुरस्तरे पतिरेदन्ताम् ज्ञातया मम स्वाहा उदायुसा स्वायुषोदहदेनागुंसेनोत्तर्जन्यस्य सुष्मेण दस्थामृतागम् अनु विश्वावदत्तयावजं धारावदन्यायव अतिगाहे महिद्विषः इमां लाजानावपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यताम् यन्नार्यवब्रूते अग्नौ लाजानावन्ति दीर्घायुरस्तरे पतिरेदन्ताम् ज्ञातया मम स्वाहा उदायुसा स्वायुषोदोहदेनागुंसेनोत्तर्जन्यस्य सुष्मेणोदस्थामृतागम् अनु विश्वावदत्त्वयावजं धारावदन्यायव अतिगाहे महिद्विषः इमां लाजानावपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यताम् यन्नार्यवब्रूतेऽग्नौ लाजानावन्ति दीर्घायुरस्तरे पतिरेदन्ताम् ज्ञातया मम स्वाहा उदायुसा स्वायुषोदोहदेनागुंसेनोत्तर्जन्यस्य सुष्मेणोदस्थामृतागम् अनु विश्वावदत्त्वयावजं धारावदन्यायव अतिगाहे महिद्विषः ओं भूस्वः ओं भो स्वाहा ओं स्व स्वाहा ओं भूर्भुवस्व स्वाहा ऐतेर्मगस्थाः नमतेर्मगस्थाः देवसवितः प्रासावीः ओं भूवतिपुरोक्तष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं लाजहोमान्ते स्वरमन्त्रेभिर्यातृणात् प्रास्तात् तमतो देवादिवैष्णुं होष्ये ऐतेर्मनिस्वा नमतेर्मनिस्वा सरस्तेर्मनिस्वा देवसवितः प्रसवा अतो देवाहन्तरतो विष्णुचक्रमे पृथिव्या सप्तां विस्वाहा इदं विष्णुचक्रमे त्रयधानि देवदं समूढमस्वागं श्रेय स्वाहा त्रीणि पदावचक्रमे विष्णुगोपादाभ्यासधर्मान् धारयन् स्वाहा विष्णोः कर्मान् विस्तेतोः अर्धानुस्तेन्द्रस्य जसगा स्वाहा तद्विष्णोः परमं पदं सदा सूर्यः दिवि विचक्षादग् स्वाहा तद्विप्रासो पुण्यमो जार्धभागं दशविन्दते विष्णोः चित्रं पदग् स्वाहा ओं भू स्वाहा ओं भो स्वाहा ओं स्व स्वाहा ओं भूर्भो स्व स्वाहा ऐते नमगस्थाः नमते नमगस्थाः सरस्ते नमगस्थाः देवसवितः प्रासावीः ओं भूः अतिपुरोक्तष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं कर्मसाफलसिद्धं परिष्टातन्त्रं करिष्ये ऐतेर्मनिस्वा नमतेर्मनिस्वा सरस्तेर्मनिस्वा दिहुतप्रसवा यदस्य कर्मणोत्तिरितं विद्यान्यूनमहाग्रम् अग्निस्वष्टाकृतं करोतु स्वाहा अग्नेः सुष्टगते स्वतः कामानः समुद्रित्रे स्वाहा अग्ने स्वाहा अग्ने नादाय स्वाहा अग्ने नमते स्वाहा प्रजापते स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्य स्वाहा सर्वाभ्यो ददाभ्य स्वाहा सर्वत्रैवादृष्टं सर्वत्रैवाणाष्टं देवतनुष्मै स्वाहा अग्नेः सुष्टगते स्वाहा वास्तुपते नमः वास्तुपते स्वाहा इन्मात्मनं यावोदग्निस्तत्पराः जातवेदावचिने स्वाहा पुनरग्निचक्षुरात्रेन्द्र बृहस्पति पुनर्वेश्वाजं चक्षात्मक्षो स्वाहा इष्टेभ्य स्वाहा वशिष्ठेभ्य स्वाहा भेषदृष्टे स्वाहा निष्कृत्ये स्वाहा देवराध्ये स्वाहा देवीभ्य स्वाहा तनूभ्य स्वाहा रुद्धे स्वाहा समुद्धे स्वाहा सरसमुद्धे स्वाहा आश्रायुतमत्याश्रायुतमषट्कर्मत्यज्ञे अतिरिक्तं कर्मण यच्छेन्नमग्न्यपर्वान् पुण्येति कल्पयन् स्वाहा यधोः शेषधिमे स्वाहा समिधस्तेजो तेजमयदे स्वाहा
यमस्य धीमे मृत्योर्मे भाई स्वाहा सूर्यस्य धीमे चक्षुर्मे भाई स्वाहा सोमस्य धीमे चित्तमे भाई स्वाहा वायुर्धीमे प्राणान्मे भाई स्वाहा ब्रह्मणो धीमे बुद्धिमे भाई स्वाहा सप्तते यज्ञे सप्त सप्तहिपा सप्तश सप्ताम प्रियाणि सप्तहोत्राः सप्तात्वा इन्द्रिय सप्तयो निरावरण स्वागतेन स्वाहा अग्निर्भुक्तं वेदिर्भुक्तं देवैर्भुक्तं पृथिवीभुक्तं ओषधि वनस्पतिं निर्वाशस्य भुक्तं अग्निजीर्णं वेदजीर्णं देवजीर्णं पृथिवीजीर्णं ओषधि वनस्पतिं निर्वाशस्य जीर्णं स्वाहा समन्तां भविष्यावतेन समादित्यैरुषसमरुद्भिः समिन्द्रेण विश्वेभिर्देवेभिरन्तां दिव्यं नभो गच्छति यत्स्वाहा सप्तते यज्ञे सप्तहिपा सप्तश सप्ताम प्रियाणि सप्तहोत्राः सप्तात्वा इन्द्रियसप्तयो निरावरण स्वागतेन स्वाहा अग्निस्त्रिपद वेदस्त्रिपद देवस्त्रिपद बुद्धिस्त्रिपद ब्रह्माद्यास्त्रिप्यन्तां ओषधि वनस्पतिं निर्वाशयन्तां दक्षप्रदा महाप्रदा महासाक्ष्यमस्त्रिप्यन्ताम् अद्यनमग्रस्थानं तेनमग्रस्थास्तेमग्रस्थादिप्रासाभिः पवित्रं स पवित्रं मे भूया स्वाहा पूर्णमसि पूर्णं मे भूया मे चेष्टाः प्राचाः देवार्चमाद्यन्तां दक्षिणाजां निर्माताः पितरमाद्यन्तां ऊर्ध्वाजाः यज्ञसंवत्सरग्निर्माद्यन्तां तद्रात्रेभ्यमाद्यन्तां दक्षिणतः परदेपणयः पश्चिमतः परदेपणयः उत्तरतः परदेपणयः दक्षिणतः विष्णुः सदनमसि पश्चिमतः विष्णुः सदनमसि प्राच्यां विष्णुः सदनमसि सर्वान् अन्यान् समूह्य ग्रन्थिं विसृज्य अद्भिः प्रोक्ष आप्यायन्त्वामिति जुहोति आप्यायन्त्वामा भवौषधयो मरुदां प्रषदयश्च दिवं गच्छततो नवृष्टिमेर्य स्वाहा शुद्ध्यन्तां देवसदनं भूतिस्मात् त्रियायुषं श्रद्ध्यवानाः त्रियायुषं दीर्घायुत्वाजा बलाजा शताजा शतञ्च वर्षे त्रियायुषम् दीर्घायुत्वाजा बलाजा शताजा शतञ्च वर्षे त्रियायुषम् ओंच मे सदश्च मे आपोहिष्टामय भोस्तान ऊर्जेदादनां महेरणाय चक्ष्ये योपश्वतमार्गस्तस्य बाध्यतेन उषतीरिव मात्रः आपो जनेधा जनः आपोहिष्टामय भोस्तान ऊर्जेदादनां महेरणाय चक्ष्ये उषतीर्य मात्रः तस्मारिङ्गमावो शिक्षया जनुधा आपो जनेधा जनः यत्यज्ञे तेजस्विनाहं तेजस्विनाहं मत्तस्य भूयासं मत्यज्ञेनाहं हरस्ते भूयासं मयि मेधा मे प्रजा मे प्रजा मयि इन्द्रियेन्द्रियं ददातु मयि मेधा मे प्रजा कायेन वाचा मनसेन्द्रियात्मना प्रतिस्वभावात् करोमि यद् सकलं परस्मै श्रीमन्नारायणाय यत् समर्पयामि ब्रह्मणे नमः सोमाय नमः यथास्थानं प्रवेशयामि अग्निपुरुषाय नमः गुरोभारं निवेदयामि आज्ञोभारं निवेदयामि सर्वं श्रीभूनीलासमेत श्रीनिवासार्पणमस्तु।
ಸರ್ವಂ ಶ್ರೀ ಭೂನೀಳ ಸಮೇತ ಶ್ರೀನಿವಾಸಾರ್ಪಣಮಸ್ತು ಎಂಬುದಾಗಿ ಸಕಲವನ್ನು ಕೂಡ ಆ ಶ್ರೀನಿವಾಸ ದೇವರ ಪಾದಪದ್ಮಗಳಲ್ಲಿ ಅರ್ಪಿಸಿ ಕರ್ಮದ ಶುದ್ಧತೆಯನ್ನು ಮತ್ತು ಅದರ ಫಲವನ್ನು ಅಕ್ಷಯವನ್ನಾಗಿ ಮಾಡಿ ಭಕ್ತರಾದೆಲ್ಲರಿಗೂ ಕೂಡ ನೀಡ್ತಾ ಇರುವಂತಹದ್ದು. ಸ್ವಾಮಿ ತನ್ನ ಕೃಪಾಪೂರ್ಣವಾದ ದೃಷ್ಟಿಯಿಂದಲೇ ಎಲ್ಲರಿಗೆ ಕಾರ್ಯಕ್ರಮದ ಕಲ್ಯಾಣೋತ್ಸವದ ಫಲವನ್ನು ನೀಡಿರುವಂಥವನಾಗಿದ್ದಾನೆ. ಅಂತಹ ಆ ಸ್ವಾಮಿಯ ಕಲ್ಯಾಣೋತ್ಸವದಲ್ಲಿ ಆಲಯ ಸಂಪ್ರದಾಯ ಶ್ರೀ ವೈಷ್ಣವ ಸಂಪ್ರದಾಯಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಂತಹ ವಾರಣ ಮಾಯರೆಂಬೆಂಬುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ಅರ್ಚಕ ವರೇಣ್ಯರು, ದೀಕ್ಷಾವಸ್ತ್ರಧಾರಿಗಳಾದಂತಹ ಅರ್ಚಕ ವರೇಣ್ಯರು, ಮತ್ತೊಂದು ಕಡೆ ಅನ್ನಮಾಚಾರ್ಯ ವಂಶಸ್ಥರು ಇವರೀರುವರು ಎದುರು ಬದಲಾಗಿ ಕುಳಿತುಕೊಂಡು 2 ತೆಂಗಿನ ಕಾಯಿಗಳನ್ನು ಉರುಳಿಸಿಕೊಳ್ಳುವುದರ ಮುಖಾಂತರ ನೆರವೇರಿಸಿಕೊಟ್ಟಿದ್ದಾರೆ. ಆ 2 ತೆಂಗಿನ ಕಾಯಿಗಳ ಉರುಳಿಸುವಿಕೆ ಅನ್ನುವಂಥದ್ದು ಒಂದು ಘಟನೆಯ ನೆನಪಿನಲ್ಲಿ ನಡೆಸುವಂತಹ ಕಾರ್ಯಕ್ರಮವಾಗಿದೆ. ಏನದು ಘಟನೆ? ತಮಿಳುನಾಡಿನ ಶ್ರೀವಿಲ್ಲಿ ಪುತ್ತೂರಿನಲ್ಲಿ 12 ಆಳ್ವಾರರಲ್ಲಿ ಒಬ್ಬರಾದಂಥವರು ವಿಷ್ಣುಚಿತ್ರವರ ಮಗಳೇ ಗೋದಾದೇವಿ ಭೂದೇವಿಯ ಅಂಶ ಸಂಭೂತಳು. ಆ ತಾಯಿ ಕನಸಿನಲ್ಲಿ 1000 ಆನೆಗಳನ್ನು ತೆಗೆದುಕೊಂಡು ಶ್ರೀಕೃಷ್ಣ ತನ್ನ ತಂದೆಯ ಬಳಿಗೆ ಬಂದು ಕನ್ಯಾದಾನ ಮಾಡುವಂತೆ ಕೇಳಿಕೊಳ್ಳುವ ದೃಶ್ಯವನ್ನು ನೋಡುತ್ತಾಳೆ. ಅದನ್ನು ತನ್ನ ಸಖಿಯರಿಗೆ ವಿವರಿಸುತ್ತಾಳೆ. ಆ ಘಟನೆಯ ನೆನಪಿನಲ್ಲಿ ನಡೆಸುವಂತಹ ಕಾರ್ಯಕ್ರಮವೇ ವಾರಣ ಮಾಯರಿಂ ಎಂಬುದಾಗಿ. ಅದಾದ ನಂತರ ಮಾಲಾ ಪರಿವರ್ತನೆ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಜಗದೊಡೆಯನ ಕೊರಳನ್ನು ಅಲಂಕರಿಸಿದಂತಹ ಗಜಮಾಲೆಯನ್ನು ಅರ್ಚಕವರೇಣ್ಯರು ಬಹಳ ಭಕ್ತಿಯಿಂದ ಸ್ವಾಮಿಯ ಪಾದಪದ್ಮಗಳನ್ನು ನಮಿಸಿ ಸ್ವೀಕರಿಸಿ ಶ್ರೀದೇವಿಯಮ್ಮನವರ ಕೊರಳಿಗೆ ಅರ್ಪಿಸಿ ಪುನಃ ಸ್ವಾಮಿಗೆ ಸಮರ್ಪಿಸಿ ಈಗ ಭೂದೇವಿಯಮ್ಮನವರ ಕೊರಳಿಗೆ ಅರ್ಪಿಸ್ತಾ ಇದ್ದಾರೆ. ಪುನಃ ಈ ಮಾಲೆಯನ್ನು ತೆಗೆದುಕೊಂಡು ಹೋಗಿ ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಅರ್ಪಿಸುವಂತಹದ್ದು. ಹೀಗೆ ಒಂದೇ ಮಾಲೆಯನ್ನು ಪರಸ್ಪರ ಬದಲಾಯಿಸುವುದರ ಮುಖಾಂತರ ಮಾಲಾ ಪರಿವರ್ತನೆ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ನೆರವೇರಿಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ ಅರ್ಚಕವರೇಣ್ಯರು. ಅದಾದ ನಂತರ ಬಿಡಿಯ ಸಿಂಹಾಸನದಲ್ಲಿರುವಂತಹ ಶ್ರೀದೇವಿ ಭೂದೇವಿ ಅಮ್ಮನವರು ಸ್ವಾಮಿಯ ಅಕ್ಕಪಕ್ಕದಲ್ಲಿಯೇ ವಿರಾಜಿಸುತ್ತಾ ಭಕ್ತ ಸಾಗರವನ್ನು ಸಂತೋಷಗೊಳಿಸುವಂತಹದ್ದು. ಆ ಶ್ರೀದೇವಿ ಭೂದೇವಿ ಸಹಿತನಾದ ಜಗದೊಡೆಯನ ದರ್ಶನವನ್ನು ಪಡಿತಾ ಇದ್ದಂತೆಯೇ ಭಕ್ತರಲ್ಲಿ ಆನಂದ, ಉತ್ಸಾಹ, ಹರ್ಷ ಅತ್ಯಧಿಕವಾದಂತಹದ್ದಾಗಿ ಕೈಗಳನ್ನು ಮೇಲೆತ್ತಿ ನಮಿಸುತ್ತಾ ಚಪ್ಪಾಳೆಯನ್ನು ತಟ್ಟುತ್ತಾ ಸ್ವಾಮಿಯ ನಾಮಸ್ಮರಣೆಯನ್ನು ಮಾಡುತ್ತಾ ತಮ್ಮ ಆನಂದವನ್ನು ಅಭಿವ್ಯಕ್ತಗೊಳಿಸ್ತಾರೆ. ಅದಾದ ನಂತರ ಶ್ರೀದೇವಿ ಭೂದೇವಿ ಸಹಿತನಾದ ಜಗದೊಡೆಯನಿಗೆ ಅಕ್ಷತಾರೋಪಣ ಕಾರ್ಯಕ್ರಮ. ಕರ್ಪೂರ ನೀರಾಜನ ಸಹಾಯ ಮಾಡಿದಂತಹ ಅರ್ಚಕರನ್ನು ಸ್ವಾಮಿಯ ಮುಂಭಾಗದಲ್ಲಿ ಕುಳ್ಳಿರಿಸಿ ಕಲ್ಯಾಣದ ಅಕ್ಷತೆ, ತಾಂಬೂಲ, ದಕ್ಷಿಣೆ ಇತ್ಯಾದಿಗಳನ್ನು ಕೊಡುವುದರೊಂದಿಗೆ ಕಾರ್ಯಕ್ರಮವನ್ನು ಪೂರ್ಣಗೊಳಿಸ್ತಾರೆ. ಸರ್ವೇ ಜನ ಸುಖಿನೋ ಭವಂತು, ಸಮಸ್ತ ಸನ್ಮಂಗಳಾನಿ ಭವಂತು, ಸರ್ವೇಪಿ ಸುಖಿನಃ ಸಂತು, ಸರ್ವೇ ಸಂತು ನಿರಾಮಯಾಃ, ಸರ್ವೇ ಭದ್ರಾಣಿ ಪಶ್ಯಂತು, ಮಾ ಕಶ್ಚಿತ್ ದುಃಖ ಭಾಗ್ ಭವೇತ್. ಅಖಿಲಾಂಡಕೋಟಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕನ ಕಲ್ಯಾಣೋತ್ಸವದಲ್ಲಿ ಈಗ ಅಕ್ಷತಾರೋಪಣ ಕಾರ್ಯಕ್ರಮ ವೀಕ್ಷಿಸಿ ಕೃತಕೃತ್ಯರಾಗೋಣ. ರಮಾರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ, ಧರಾರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ, ಶ್ರೀನಿವಾಸ ಗೋವಿಂದ. పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. ముత్యాల మెడ
పెడమరలి నవ్వీనే పెండ్లి కూతురు